भविष्यपुराणम् उत्तरपर्व 39-अधिकशततमोऽध्यायः। देवपूजाफलव्रतवर्णनम्। श्रीकृष्ण उवाच। ये मानवास्त्रिदशमूर्तिनिकेतनानि कुर्वन्ति साधुजनदृष्टे मनोहराणि तेषामृतेत्थ परमार्थमये शरीरे लोके परिभ्रमति कीर्तिमयं शरीरं यक्कारयेद्वारसिता भ्रगौरमुत्तम् असोदधवलायतनं सुराणां चन्द्रवदात भवने दिवि लब्धसौख्यम् राज्यश्रियं स भुवि बोधयुतामुपैति एकारयन्ति सुरसद्मसो देवतानाम् अर्च सुवर्णरजताय सशैलताम्राः सामन्तमौलिमणिरश्मि सममर्चितास्ते सिंहासनेऽङ्गदकिरीटभृतो बभान्ति एमेरुमौलिसुरसङ्घकृताभिषेकाः पञ्चामृते सुरवरानभेषेचयन्ति ते दिव्यकल्पमभिधार्य सुरेश्वरत्वम् राज्याभिषेकमतुलं पुनराप्नुवन्ति ये शैलराजमलयोद्भवचन्दनेन सत्कुङ्कुमेन च सुराननो लेपयन्ति ते दिव्यगन्धपटवास सुगन्धिदेहा नन्दन्ति नन्दनवनेषु सहाप्सरोभिः गन्धाढ्यजातिकमलोत्पल दिव्यपुष्पैर्देवान्नवैरनुदिनं ननु एर्चयन्ति पुष्पोत्तमैर्नरपतित्वमवाप्यतेऽपि यास्यन्ति कुन्दधवलामचिरेण सिद्धिम् आमोदिभिर्हिमतुरुष्कसुगन्धधूपैर्ये मानवा सुरवरानपे धूपयन्ति कर्पूरधारनिभगन्धवराभिरामे स्वर्गे विमानवति ते भवने रमन्ते दोधूयते कनकदण्डविराजितैश्च सच्चामरैर्धवलकुण्डल सुन्दरीभिः दिव्याम्बरस्रगनुलेपनभूषिताङ्गाम् कृत्वा सुरेशभवनाम्बरवस्त्रपूजाम् दीप्यते दिनकरोज्ज्वल पद्मरागं रत्नप्रभाचुरितहेममये विमाने दिव्यांगना परिवृतो नयनाभिरामः प्रज्वाल्य दीपममलं भवने सुराणाम् यो जागरं सुरवराभिमतो ददाति चैत्रोत्सवादिदिवसेष्वपि तूर्यनादैः वीणा सुवेणुमधुरस्वरभाषिणीभिः सङ्गीयते च सकृशोदरकिन्नरीभिः कुर्वती ये सधुपलेन धातुरागं सम्मार्जनं सुरवरायतनेऽनुरक्ताः मुक्ता कलापमपि काञ्चन भक्तिचित्रैर्वैढूर्यकृट्
वृष्टिमतले दिवि ते वसन्ति दद्याच्च यः परमभक्तियुतसुराणां घण्टावितानवरचामरमातपत्रम् केयूरहारमणिकुण्डलभूषितोऽसौ रत्नाधिपो वसति भूतलचक्रवर्ती अभ्यर्चयेत् प्रतिवच कुसुमैर्विचित्रैर्देवादिदेव परिसंस्तुतपादपद्मान् भक्त्या प्रहृष्टमनस प्रणमन्ति देवां ते भूर्भुवस्वर्महिमाप्तफला भवन्ति ते भूर्भुवस्वर्महिमाप्तफला भवन्ति इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे देवपूजाविधिवर्णनं नामैकोनत्रिंशत् उत्तरशततमोऽध्यायः।